स्नानं समर्पयामि। अभिषेकस्नानानन्तरेण शुद्धोदकस्नानं समर्पयामि। पंचामृत ठेवा बाजूला। उजव्या हातात तुरटी घ्या तुमच्या। मी पाणी घालतो, धुवून घ्या फक्त। आहे तिकडे जेवणात दिले जेवण। पुसून घ्या। श्री सत्यनारायण सांगा सपरिवार देवताभ्यो नमो नमः। शुद्धोदक स्नानानंतरेण उद्वर्तनं समर्पयामि। गंध लावायचा त्या मूर्तीला। मांगलिक स्नानं, उष्णोदक स्नानं समर्पयामि। परत होती तशी जागेवर ठेवून द्यायची। सावकाश, समोर तुमच्याकडे नजर पाहिजे। सर्वभूषादिके सोमलोकलज्जा निवारणे ममोपवादितं तुभ्यं वाससि पृथिव्यां श्री सत्यनारायणाय नमो नमः। वस्त्रोपवस्त्रार्थे अक्षता व्हायच्या। अक्षतां समर्पयामि। श्री सत्यनारायण सांगाय सपरिवार देवताभ्यो नमो नमः। देव देव नमस्ते, त्राहि मां भवसागरा ब्रह्मसूक्तं सोत्तरीयं गृहाण पुरुषोत्तमं। श्री सत्यनारायण सांगाय सपरिवार नमो। वस्त्रोपवस्त्रार्थे अक्षतां समर्पयामि। परत थोड्याशा अक्षता व्हायच्या। एक फुल गंधात बुडवून बाळकृष्णाच्या मूर्तीवरती व्हायचं। श्रीखंडं चंदनं दिव्यं गंधाढ्यं मनोहरं विलेपनं सुरश्रेष्ठं चंदनं पृथिव्यां श्री सत्यनारायण सांगाय सपरिवार देवताभ्यो नमो नमः। विलेपनार्थे चंदनं समर्पयामि। थोड्याशा अक्षता व्हायच्या। अक्षता तंडुला शुभ्रा कुंकुमेन विराजिता मया निवेदिता भक्त्या गृहाण परमेश्वर श्री सत्यनारायण सांगाय सपरिवाराय नमो नमः। अक्षतां समर्पयामि। तुम्ही वहिनी हळद आणि कुंकू व्हायचं। हरिद्रा सुवर्णवर्णाभा सर्व सौभाग्यदायिनी सर्वालंकार मुख्यायी देवी त्वं प्रतिभूतां श्री सत्यनारायणाय नमः। हरिद्रां समर्पयामि। हरिद्रां चूर्ण संयुक्तं कुङ्कुमं कामदायकं वस्त्रालङ्करणं सर्वं देवी त्वं प्रतिभूतां श्री सत्यनारायण नमः। सांगाय सपरिवारं कुंकुमं समर्पयामि। त्यात काजळ आहे का? थोडंसं काजळ असलं बरं। श्रीदेवे नमो नमः। कज्जलं समर्पयामि। उच्चारण संकाशं जपाकुसुमसन्निधं सीमन्तभूषणाकायं सिंदूरं प्रतिगृहीतां। त्या दुसऱ्या द्रोणात जे सिंदूर आहे ना, तो पण थोडावरती व्हायचा। सिंदूरं प्रतिगृहीतं श्रीदेवे नमो नमः। सिंदूरं समर्पयामि। माङ्गल्यतनु मणिभिर्मुक्ताफलविराजितं कंठस्य भूषणार्थाय कंठसूत्रं समर्पयामि। तसं ओटीचं साहित्य ठेवलेलं आहे त्याच्यावर एक पळी पाणी घालायचं। कंठस्य भूषणार्थाय कंठसूत्रं समर्पयामि। श्रीदेव्ये नमो नमः। कंठसूत्रं समर्पयामि। काचस्य निर्मितं दिव्यं कङ्कणं च सुरेश्वरी हस्तालङ्करणार्थाय कङ्कणं प्रतिदिव्यं श्रीदेव्ये नमो नमः। कङ्कणं समर्पयामि। ज्योत्स्नापते नमस्तुभ्यं नमस्ते विश्वरूपिणे नानापरिमलद्रव्याणि गृहाण परमेश्वर श्री सत्यनारायण सांगाय परिवार देवताभ्यो नमो नमः। नानापरिमलद्रव्याणि च समर्पयामि। त्यातलं फूल, बेल आणि तुळशीची पानं वरती व्हायची। चालू करून बघ हा। येता का परत पाणी. माल्यादीनि सुगंधिनी मालत्यादीनि मया मया वृतानि पूजानि पुष्पाणि प्रतिदां श्री सत्यनारायण सांगाय परिवार देवताभ्यो नमो नमः। ऋतुकालोद्भव पुष्पं तुलसीपत्रं बिल्वपत्रं समर्पयामि। नमस्कारान् समर्पयामि। नमस्करोमि। बिल्वप्रवाल तुलसीदलमालती स्वां पूजयामि। जगदीश्वर मे प्रसीद। श्री सत्यनारायण सांगाय परिवार देवताभ्यो नमो नमः। चालू कर, चालू कर। ते विषय दादा आणि फोन करू का तुका काय करू फोन? हा? काय नको? श्री सत्यनारायण सांगाय परिवार देवताभ्यो नमो नमः। यथा लाभ तुलसी पत्र समर्पणे विनियोगः। एक पळीभर पाणी हातावर घेऊन सामानात सोडायचं। आता रिपेअर वाला बोलवू गो. आता ती पत्रावळ आहे ना तुळशीच्या पानांची, ती हातात घ्या तुमच्या। केलं चालू? आता चालू केलं। हा, थांब आधी चालू ठेवा। हे बघा, हे असं तरी घालायचं किंवा एक एक पान काढून घालायचं, वरती घालत राहायचं। 1000 तुळशी घालायचे आहेत। वाहताना तुम्ही कृष्णाय नमः, कृष्णाय नमः असं म्हणत राहायचं। श्री कृष्णाय नमो नमः। हरि ओम। केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविंदाय नमः, विष्णवे नमो, विष्णवे नमो, विष्णवे नमो नमः। मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, लगेच बंद करू। विस्मये नमो नमः, विष्णवे नमो नमः, वषट्काराय नमः, भूतभव्य भवद्प्रभवे नमः, भूतभृते नमः, भूतभृते नमः, भावाय नमः, भूतात्मने नमः, भूतभावनाय नमः, भूतात्मने नमः, परमात्मने नमः, मुक्तानां परमाय गतये नमः, अव्ययाय नमः, पुरुषाय नमः, साक्षिणे नमः, क्षेत्रज्ञाय नमः, अक्षराय नमः, योगाय नमः, योगविन्दानेतरे नमः, प्रधानपुरुषेश्वराय नमः, नारसिंहवपुषे नमः, श्रीमते नमः, केशवाय नमः, पुरुषोत्तमाय नमः, सर्वाय नमः, शर्वाय नमः, शिवाय नमः, स्थाणवे नमः, भूतादये नमः, निधये अव्ययाय नमः, संभवाय नमः, भावनाय नमः, भर्त्रे नमः, प्रभवाय नमः, प्रभवे नमः, ईश्वराय नमः, स्वयंभुवे नमः, शंभवे नमः, आदित्याय नमः, पुष्कराक्षाय नमः, महास्वनाय नमः, अनादिनिधनाय नमः, धात्रे नमः, विधात्रे नमः, धातुरुत्तमाय नमः, प्रमेयाय नमः, ऋषिकेशाय नमः। पद्मनाभाय नमः अमरप्रभवे नमः विश्वकर्मणे नमः मनवे नमः षष्ठे नमः सविष्ठाय नमः सवीराय ध्रुवाय नमः अग्रायाय नमः शाश्वताय नमः कृष्णाय नमः लोहिताक्षाय नमः प्रतर्दनाय नमः प्रभूताय नमः त्रिककूटधाम्ने नमः पवित्राय नमः मंगलाय परस्मै नमः ईशानाय नमः प्राणदाय नमः प्राणाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः प्रजापते नमः हिरण्यगर्भाय नमः भूगर्भाय नमः माधवाय नमः मधुसूदनाय नमः ईश्वराय नमः विक्रमिणे नमः धन्विने नमः मेधाविने नमः विक्रमाय नमः क्रमाय नमः अनुत्तमाय नमः दुराधर्षाय नमः कृतज्ञाय नमः कृते नमः आत्मवते नमः सुरेशाय नमः शरणाय नमः शर्मणे नमः विश्वरेतसे नमः प्रजाभवाय नमः अन्ने नमः संवत्सराय नमः व्यालाय नमः प्रत्ययाय नमः सर्वदर्शनाय नमः जयाय नमः सर्वेश्वराय नमः सिद्धाय नमः सिद्धये नमः सर्वादये नमः अच्युताय नमः विशाखपये नमः रम्यात्मने नमः सर्वयोगविनिसृताय नमः वसवे नमः वसुमनसे नमः सत्याय नमः समात्मने नमः संहिताय नमः समाय नमः अमोघाय नमः पुंडरीकाक्षाय नमः वृषकर्मणे नमः वृषकर्मणे नमः वृषाकृतये नमः रुद्राय नमः पौषरसे नमः बभ्रवे नमः विश्वयोनये नमः शुचिश्रवे नमः अमृताय नमः शाश्वतस्थानवे नमः वरारोहाय नमः महातपसे नमः सर्वगाय नमः सर्ववि भानवे नमः विशक्सेनाय नमः जनार्दनाय नमः वेदाय नमः वेदविदे नमः अव्यङ्गाय नमः वेदाङ्गाय नमः वीराय नमः कवये नमः लोकाध्यक्षाय नमः सुराध्यक्षाय नमः धर्माध्यक्षाय नमः कृताकृताय नमः चतुरात्मने नमः चतुर्व्युवाय नमः चतुर्दंष्ट्राय नमः चतुर्भुजाय नमः राधिष्णवे नमः भूषणाय नमः भूते नमः सहिष्णवे नमः जगदादियाय नमः अनघाय नमः विजयाय नमः जेत्रे नमः विश्वयोनये नमः पुनर्वसवे नमः पन्द्राय नमः भावनाय नमः प्रांशवे नमः अमोघाय नमः शुचये नमः उद्भुताय नमः अतीन्द्राय नमः सग्रहाय नमः सर्गाय नमः धृतात्मने नमः नियमाय नमः यमाय नमः वेद्याय नमः वैद्याय नमः सदा योगिने नमः विरग्ने नमः माधवाय नमः मधवे नमः अतीन्द्रियाय नमः महामायाय नमः महोत्साहाय नमः महाबलाय नमः महाबुद्धये नमः महावीर्याय नमः महाशक्तये नमः महादिते नमः निर्देशोपजे नमः श्रीमते नमः मयात्मने नमः महादरिद्रुगे नमः महेश्वासाय नमः महिर्भर्त्रे नमः श्रीनिवासाय नमः सन्तागते नमः निरुद्धाय नमः सुरानन्दाय नमः गोविन्दाय नमः गोविन्दापते नमः मरीचये नमः दमनाय नमः हंसाय नमः सुपर्णाय नमः भुजगोत्तमाय नमः हिरण्यनाभाय नमः सुतपसे नमः पद्मनाभाय नमः प्रजापतये नमः मृत्यवे नमः सर्वदृशे नमः सिंहाय नमः सन्धातये नमः सन्धिमते नमः सीराय नमः अजाय नमः दुर्मर्षणाय नमः शास्त्रे नमः विशुद्धात्मने नमः सुरारिगणे नमः गुरवे नमः आणि मग तुम्ही लगेच गुरुत्तमाय नमः धाम्ने नमः सत्याय नमः सत्यपराक्रमाय नमः निमीषाय नमः निमीषाय नमः स्रग्विणे नमः वाचस्पते उदाराधिये नमः अग्रण्ये नमः ग्रामण्ये नमः श्रीमते नमः न्यायाय नमः नेत्रे नमः समीरणाय नमः सहस्रमूर्धे नमः विश्वात्मने नमः सहस्राक्षाय नमः सहस्रपदे नमः वर्तनाय नमः निवृत्तात्मने नमः संवृत्ताय नमः सम्प्रमर्दनाय नमः अहं संवर्तकाय नमः वन्ये नमः नीलाय नमः धरणीधराय नमः सुप्रसादाय नमः प्रसन्नात्मने नमः विश्वध्रुगे नमः विश्वभुजे नमः विभवे नमः सत्कृत्ये नमः सत्कृत्याय नमः साधवे नमः जन्नवे नमः नारायणाय नमः नारायण नमः असंख्येयाय नमः प्रमेयाय नमः विशिष्टाय नमः शिष्टकृते नमः सिद्धे नमः सिद्धार्थाय नमः सिद्धसङ्कल्पाय नमः सिद्धिदाय नमः सिद्धिसाधनाय नमः वृषाहिणे नमः वृषभाय नमः विश्वणे नमः विश्वप्रियाय नमः विश्वोत्तराय नमः वर्धनाय नमः वर्धमानाय नमः विदिताय नमः श्रुतिसागराय नमः सुभुजाय नमः दुर्धराय नमः वाङ्गिने नमः महेन्द्राय नमः वसुदाय नमः वसुदे नमः नैकरूपाय नमः बृहद्रूपाय नमः क्षितिविष्टाय नमः प्रकाशनाय नमः ओजस्तेजो द्युतिधराय नमः प्रकाशात्मने नमः प्रतापनाय नमः वृद्धाय नमः स्पष्टाक्षराय नमः मन्त्राय नमः चन्द्रांशवे नमः भास्करद्युते नमः अमृतांशुद्भवाय नमः भानवे नमः सुरविन्दवे नमः सुरेश्वराय नमः उषदाय नमः जगदस्येतवे नमः सत्यधर्मपराक्रमाय नमः। गोल लावा, मागे पण लावला तरी चालेल। भूतभव्यभवन्नाथाय नमः पवनाय नमः पावनाय नमः अनलाय नमः कामघ्ने नमः कामकृते नमः कान्ताय नमः कामाय नमः कामप्रदाय नमः प्रभवे नमः युगाधिकृते नमः युगावर्ताय नमः नैकमायाय नमः महाशनाय नमः दृश्याय नमः व्यक्तरूपाय नमः सहस्रजिते नमः अनन्तजिते नमः इष्टाय नमः विशिष्टाय नमः शिष्टेष्टाय नमः शिखण्डिने नमः नहुषाय नमः भूषाय नमः क्रोधग्ने नमः क्रोधकृत्कर्त्रे नमः विश्वबाहवे नमः महीधराय नमः अच्युताय नमः प्रथिताय नमः प्राणाय नमः प्राणदाय नमः वासवानुजाय नमः पानिधये नमः अधिष्ठानाय नमः अप्रमत्ताय नमः प्रतिष्ठिताय नमः स्कन्धाय नमः स्कन्धधराय नमः धूर्याय नमः वरदाय नमः वायुवाहनाय नमः वासुदेवाय नमः बृहद्वानवे नमः आदिदेवाय नमः पुरन्दराय नमः अश्वताय नमः तारणाय नमः ताराय नमः शूराय।